अथ सूर्यसिद्धान्तः मध्यमाधिकारः। यथा स्वभगणाभ्यस्तो दिनराशिः कुवासरैः विभाजितो मध्यगत्या भगणादिग्रहो भवेत्। एवं स्वशीघ्रमन्दोच्चा ये प्रोक्ताः पूर्वयायिनः विलोमगतयः पातस्तद्वच्चक्राद्विशोधिताः। 12 घुरोर्याता भगणा वर्तमानकैः राशिभिः सहिताः शुद्धाः षष्ट्यास्युर्विजयादयः। विस्तरेणैतदुदितं संक्षेपाद्व्यावहारिकम् मध्यमानयनं कार्यं ग्रहाणामिष्टतो युगात्। अस्मिन् कृतयुगस्यान्ते सर्वे मध्यगता ग्रहाः विनातु पातमन्दोच्चान् मेषादौ तुल्यतामिताः। मकरादौ शशाङ्कोच्चं तत्पातस्तु तुलादिकः निरंशत्वं गताश्चान्ये नोक्तास्ते मन्दचारिणः। योजनानि शतान्यष्टौ भूकर्णोद्विगुणानि तु तद्वर्गतो 10 गुणात् पदं भूपरिधिर्भवेत्। लम्बज्याघ्नस्त्रिजीवाप्तः स्फुटो भूपरिधिः स्वकः तेन देशान्तराभ्यस्ता ग्रहभुक्तिर्विभाजिता। कलादि तत्फलं प्राच्यां ग्रहेभ्यः परिशोधयेत्। रेखा प्रतीचि संस्थाने प्रक्षिपेत्स्युः स्वदेशजाः। राक्षसालय दैवौकः शैलयोर्मध्यसूत्रगाः रोहितकमवन्ती च यथा सन्निहितं सरः। अतिथ्योन्मीलनाद्यन्दोर्दिक्सिद्धिर्गणिता गतात् यदा भवेत्तदा प्राच्यां स्वस्थानं मध्यतो भवेत्। अप्राप्य च भवेत् पश्चात् देवं वापि निमीलनात् तयोरन्तरनाडीभिर्हन्यात् भूपरिधिं स्फुटम्। षष्ट्या विभज्य लब्धैस्तु योजनैः प्रागथापरैः स्वदेशः परिधौ ज्ञेयः कुर्याद्देशान्तरं हितैः। वारप्रवृत्तिः प्राग्देशे क्षपार्धेऽप्यधिके भवेत् तद्देशान्तरनाडीभिः पश्चाद्दूने विनिर्दिशेत्। इष्टनाडी गुणाभुक्तिः षष्ट्या भक्ता कलादिकं गतेशोध्यं युतं गम्ये कृत्वा तात्कालिको भवेत्। भचक्रलिप्ता शेत्यंशं परमं दक्षिणोत्तरं विक्षिप्यते स्वपातेन स्वक्रान्त्यन्तादनुष्णुगुः। तन्नवांशं द्विगुणितं जीवस्त्रिगुणितं कुजः बुधशुक्रार्कजाः पातैर्विक्षिप्यन्ते चतुर्गुणम्। एवं त्रिघ्नरन्ध्रार्करसार्कार्कादशाहताः चन्द्रादीनां क्रमादुक्ता मध्यविक्षेपलिप्तिकाः। इति सूर्यसिद्धान्ते मध्यमाधिकारः।